मार्गशीर्ष मासातील आजचा गुरुवार श्री क्षेत्र त्र्यंबकेश्वर येथे साईबाबांना अभिषेक करण्यात येतोय. सहस्रशी रेखाप्रगाद भूमी सर्वत्र सुवादिष्ट शांगम गुरु कैवलम सर्वजभूतश्च भाव्यंबा उत्तामने तद्वशेषानो यदन्यनातिरोहते तामस महिमतो जाजंशपूर्वकः पादोस्य विश्वाभूतानि ते पादस्यावर्तन्ते वित्रिपाऊर्ध्व उदयत्पूर्वकः पादोस्य हा भवत् पुनः ततो विपमित्रामसा शनानशने अभिततो विराडयायतो विराजादिपूर्वकः सजात्वत्यैक्षत पश्चात् भूमिमोदो पुरा तस्मात् सर्वभूतः सम्रेदम्रेकदाजम् पशुस्ताव चक्रेवाय व्यनारिणे ग्राम्यशे तस्मात् सर्वभूतरेचः सामानि जन्दिरे छन्दांसि जन्दिरे तस्मात् तेजु तस्मात् अजायत तस्मादश्वा अजायन्त ये केजो भयादतः गावो जन्दिरे तस्मात् तस्मात् जाता जावयत् जन्बरीच पुरुषं जातमकृतः तेन देवाय जन्ते साध्यरे कयश्चये जत्पुरुखं वेदो कथितावे कल्पयन्नम् मुखं किमस्यासि किं बाहु किमुरुपादा उच्यते ब्राह्मणोऽसि मुखमासि बाहुराजनगतः गुरु तदस्य च वैश्यापत्राणि शूद्रो अजायत चन्द्रमा मनसो जातक्षसोः सूर्य अजायत क्षोत्रात् वायुष्य प्राणस्य मुखात् दग्निरजायत ओम साईराम.